जयतु श्रीरामः। वयमिदानीं गयास्थ श्रीमदुत्तरादिमठे स्मः। अत्र त्रिमतस्थानां कृते स्वकर्मानुष्ठानार्थम् अत्र व्यवस्था विद्यते इति अत्रस्थ व्यवस्थापकाः सूचयन्ति। विशेषतः गयायां पञ्चचत्वारिंशत् श्राद्धानि कर्तव्यानि इति पुराणवाक्यं वर्तते इति वदन्ति। किन्तु समयाभावात् अवकाश अभावात् प्रायः त्रिस्थलेषु नाम मन्दिरस्य पृष्ठतः एव फल्गुनदी प्रवहति। आदौ श्राद्धं कर्तुं योग्यतासिद्ध्यर्थं फल्गुनद्याम् एकं श्राद्धं, तदनन्तरं द्वितीयं श्राद्धं विष्णुपादसन्निधाने, तथैव तृतीयश्राद्धम् अक्षय्यवटच्छायायां कर्तव्यमिति पुराणवाक्यानि वदन्ति। इत्यतः पुराणवाक्ये उक्तवत् वेष्टव्याः बहवः पुत्राः यद्येकोऽपि गयां व्रजेत् इत्युक्तिवत् पितॄणाम् उद्धारणार्थं जन्मनि यस्य पितॄणां कृते श्राद्धं कर्तुं योग्यता वर्तते सः अत्र सकृद्वा आगत्य श्राद्धादिकं कृत्वा पितॄणाम् उद्धारणार्थम् अत्र भगवन्तं प्रार्थनीयम् इति पुराणवाक्यानि वदन्ति। जयतु श्रीरामः, जयतु भारतं, जयतु संस्कृतम्।